नमस्ते समृद्धि वार्ता श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। भारतराष्ट्रे मोबैल उपभोक्तॄणां स्त्रीणां संख्यायां केरलवनिताः चतुर्थस्थानं समागताः। देशीय स्टाटिस्टिक्स् ऑफिस NSO द्वारा आगते विज्ञापने केरलवनिताः 85% मोबैल उपयोगं कुर्वन्ति इति वार्ता। गोवा, लडाख, मिजोराम वनिताः एव मोबैल उपयोगे केरलवनितानाम् अग्रे तिष्ठन्ति। अङ्गमाली शबरिगिरि रेल्मार्ग विकासार्थं नूतनपद्धतिः आविष्करोति। 25 वर्षात् पूर्वं प्रवृत्तिपथम् आनीता इयं पद्धतिः विविधकारणेन अतीव विलम्बेन एव चरति स्म। पद्धत्याः पुनरारम्भार्थं केरलराज्य मुख्यमन्त्री श्री पिणराई विजयन महोदयः केन्द्र रेल्वे मन्त्रिणः श्री अश्विनी वैष्णव महोदयेन साकं चर्चां कृतवान् अस्ति। 11,100 किलोमीटर् दूरं वहत्याम् अस्यां रेल रथ्यायां 14 रेल निस्थानानि सन्ति। जुलै मासे रेल निर्माण भूमीनां सम्पादनार्थं विज्ञापनं कर्तुं सर्वकारेण निश्चिताय। यदि प्रवृत्तिपथं गच्छेत् तर्हि इडुक्की जिल्लायां प्रथम रेल गतागतस्य आरम्भः भविष्यति। लक्षशानां तीर्थाटकानां यात्रिकाणां पर्यटकानां च कृते अत्यन्तम् अनुग्रहजनकं भवति एषा रथ्या। धन्यवादः।